श्रीमद् वाल्मीकि रामायणं किष्किंधा कांडं एकोन विंशः सर्गः वाली वद श्रवणा शोक संतप्ता तारा किष्किंधा तो वाली समीपम आगंतुम निर्ययो राम भयात् प्रपलायमाना अतो मार्ग मध्ये मिलित वानरा भयोत्पादनेन ताराम सन्निविवर्तयिषवः संतो नगर रक्षणांगद अभिषेचनादीनि प्रास्तावयन् तान् निराकृत्य रणांगनमापतन्ति तारा रणशय्या शायिनं वालिनं रामादीन् चापश्यत् सवानर महाराजः शयानशरपीडितः प्रत्युक्तो हेतुमद्वाक्यैर्नोत्तरं प्रतिपद्यत अश्मभिः परिभिन्नाङ्गः पादपैराग आहतो भृशं रामबाणेन चाक्रान्तो जीवितान्ते मुमोहसः तं भार्या बाणमोक्षेण रामदत्तेन संयुगे हतं प्लवगदा शार्दूलं तारा शुश्राववालिनं सा समुत्रा प्रियं सपुत्रा प्रियं श्रुत्वा अवधं भर्तुः सदा सुदारुणं निष्पपातभृशं तस्मात् उद्विग्नो गिरिकन्दरात् ये त्वं गद परीवारा वानरा हि महाबलाः ते सकार्मुकमालोक्य रामं त्रस्ताः प्रदुद्रुवुः साददर्श ततस्त्रस्तान् हरिणा पततो द्रुतं यूतादिव परिभ्रष्टान् मृगान् निहत यूतपान् तानुवाच समासाद्य दुःखितान् दुःखिता सती रामवित्रासितान् सर्वान् अनुबद्धानि विवेशुभिः वानरा राजसिंहस्य यस्य यूयं पुरस्सराः न तं विहाय सुवित्रस्ता कस्माद्ध्रुवत दुर्गताः राज्यहेतोः स चेद्दाता भ्रात्रा क्रूरेण पातितः रामेण प्रसूतैर्दूरान् मार्गणैर्दूरपातिभिः कपिपत्न्या त्वच श्रुत्वा कपयः कामरूपिणः प्राप्तकालमविश्लिष्ट मोचुर्वचनमङ्गनां जीवपुत्रेणिवर्तस्व पुत्रं रक्षस्यव चाङ्गदम् अन्तको रामरूपेण हत्वा नयति वालिनम् क्षिप्रान् वृक्षान् समाविद्य विपुलाशतताशिलाः वाली वज्रसमैर्बाणैर्विज्रेणेव निपातितः अभिभूतमिदं सर्वं विद्रुतं वानरं बलम् अस्मिन् प्लवगशार्दूले हते शक्रसमप्रभे रक्षतां नगरी शूरैरङ्गदश् चाभिषिच्यतां पदस्थं वालिनः पुत्रम् बाजिष्यन्ति प्लवङ्गमाः अथवा रुचितं स्थानम् इहत्ते रुचिरानने आविशन्ति च दुर्गाणि क्षिप्रमध्यैव वानराः अभार्या सह भार्या च सन्त्यत्र वनचारिणः लुब्धेभ्यो विप्रलब्धेभ्य स तेभ्यो नः सुमहद्भयम् अल्पान्तरगतानां तु श्रुत्वा वन वचनमङ्गना आत्मनः प्रतिरूपं सा बभाषे चारुहासिनी पुत्रेण मम किं कार्यं राज्येनापि किमात्मना कपिर्सिंहमहाभागे तस्मिन् भर्तरि नश्यति पादमूलं गमिष्यामि तस्यैवाहं महात्मनः योऽसौ राम प्रयुक्तेन शरेण विनिपातितः एवमुक्त्वा प्रदुद्राव रुदति शोकमूर्छिता शिरश्चोरश्च बाहुभ्यां दुःखेन समभिघ्नति सा व्रजन्ति ददर्शात पतिं निपतितं भुवि हन्तारं वानरेन्द्राणां समरेष्वनिवर्तिनां क्षेप्तार
पर्वतेन्द्राणा वज्रणा वज्राणामिव वासवं महावातसमाविष्टं महामेघौघनिस्वनं शक्रतुल्यपराक्रान्तं दृष्ट्वेवोपरतं घनं नर्दन्तं नर्दतां भीमं शूरं शूरेण पातितं शार्दूलेनामि शस्यार्ते मृगराजमिवाहतम् अर्चितं सर्वलोकस्य सपताहं सवेदिकं नागहेतोः सुपर्णेन चैत्यमुन्मतितं यथा अवष्टभ्यावतिष्ठन्तं ददर्श धनुरूर्जितं रामं रामानुजं चैव भर्तुश्चैव तथानुजम् तानतीत्य समासाद्य भर्तारं निहतं रणे समीक्ष्यवतिता भूमौ सम्भ्रान्ता निपपातः सुप्तेव पुनरुत्थाय आर्यपुत्रेति वादिनी रुरोदसा पतिं दृष्ट्वा संवीतं मृत्युदामभिः तामवेक्ष्यतु सुग्रीवः कोशान्तीं कुररीमिव विषादमगमत्कष्टं दृष्ट्वा चाङ्गदमागतम् इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे एकोनविंशः सर्गः।